वालिमस्कृताय वालिमस्कृतायेति वालिमः कृताय ओषधीनां पतये नमः नमो नमः उच्चैर्घोषाय उच्चैर्घोषाय क्रन्दयते उच्चैर्घोषाय घोषाय क्रन्दयते भक्तीनां क्रन्दयते क्रन्दयते भक्तीनां पतये नमः नमो नमः कृत्स्नवीताय धावते कृत्स्नवीतायेति कृत्स्नवीताय धावते सत्वनां पतये नमः इति नमः सहमानाय विद्याधिने व्याधिनां व्याधिनीनां व्याधिनीनां पतये पतये नमः नमो नमः ककुभाय रङ्गिने स्तेनानां पतये नमो नमः शङ्किणेषु धीमते तस्कराणां पतये नमो नमः वञ्चले परिवञ्चले परिवञ्चल इति परिवञ्चले पतये नमः नमो चेरवे चेरव इति चेरवे परिचरायेति परिचराय पतये नमः श्रीकाविभ्यः श्रीकाविभ्य इति श्रीकाविभ्यः पतये नमः नमो श्रीमद्भ्यः प्रकृन्दानां पतये गिरिचराय कुरुच्चानां पतये नमो नमः श्रवद्भ्यो धन्वाविभ्यश्च ओ नमः आनन्दानेभ्यः प्रविधानेभ्यः प्रविधानेभ्यश्च नमो नमः आयच्छद्भ्यो विसृजद्भ्यः विसृजद्भ्यश्च नमो नमः अस्यभ्यो विद्युद्भ्यः विद्युद्भ्यश्च नमो नमः आसीनेभ्यः शयानेभ्यः नमो नमः स्वरभ्यो जाग्रद्भ्यः जाग्रद्भ्यश्च नमो नमः तिष्ठद्भ्यो धावद्भ्यः धावद्भ्यश्च नमो नमः सभाभ्यः सभापतिभ्यः सभापतिभ्यः इति सभापतिभ्यः नमो नमः अश्वपतिभ्यश्च व्याधिनीभ्यो विविध्यन्तेभ्यः विविध्यन्तेभ्यश्च हतेभ्यश्च ओ नमः
रथिभ्यः रथिभ्यो रथेभ्यः रथिभ्यैति रथेभ्यः रथेभ्यश्च नमः ओ नमः नमो नमः ओ रथेभ्यः रथेभ्यो रथपतिभ्यः रथपतिभ्यश्च रथपतिभ्यैति रथपतिभ्यः ओ नमः नमः क्षत्रुभ्यः शत्रुभ्यः समसेनाभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यश्च सेनानिभ्यैति सेनानीभ्यः ओ नमः क्षत्रुभ्यः शत्रुभ्यः सङ्ग्रहेतृभ्यः सङ्ग्रहेतु क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च सङ्ग्रहेतृभ्यैति सङ्ग्रहेतृभ्यः ओ नमः नमस्तक्षभ्यः रक्षभ्यो रथकालेभ्यः तक्षस्यैति तक्षभ्यः रथकालेभ्यश्च रथकालेभ्यैति रथकालेभ्यः ओ नमः कुलालेभ्यः कुलालेभ्यः कर्मालेभ्यः कर्मालेभ्यश्च ओ नमः ओ नमः पुरुषेभ्यः दृष्टेभ्यो निषादेभ्यः विषादेभ्यश्च ओ नमः ओ नमः शुकृभ्यः शुकृभ्यो धन्वकृभ्यः शुकृभ्यैति शुकृभ्यः धन्वकृभ्यश्च नकृभ्यैति नकृभ्यः ओ नमः मृगयुभ्यः स्वनिभ्यः मृगयुभ्यैति मृगयुभ्यः स्वनिभ्यश्च स्वनिभ्यैति स्वनिभ्यः ओ नमः ओ नमः अश्वभ्यः अभ्यश्वपतिभ्यः अश्वभ्य इति श्वभ्यः स्वपतिभ्यश्च स्वपतिभ्यैति स्वपतिभ्यः ओ नमः इति नमः भवाय भवाय च रुद्राय रुद्राय च नमः शर्वाय सर्वाय च पशुपतये पशुपतये च पशुपतय इति पशुपतये नमः ओ नीलग्रीवाय नीलग्रीवाय च नीलग्रीवायेति नीलग्रीवाय श्रीकण्ठाय श्रीकण्ठाय च श्रीकण्ठायेति श्रीकण्ठाय नमः वर्धिने वर्धिने च युक्तकेशाय युक्तकेशाय च युक्तकेशायेति युक्तकेशाय नमः सहस्राक्षाय सहस्राक्षाय च सहस्राक्षायेति सहस्राक्षाय शतधन्वने शतधन्वने च शतधन्वन इति शतधन्वने नमः नमो गिरिशाय गिरिशाय च शिविष्टाय श्रीविष्टाय च शिविष्टायेति शिविष्टाय नमः नमो मीढुष्टमाय श्रीकृष्णमाय च मीढुष्टमायेति मीढुतमाय शुभदे शुभदे च शुभद इति शुभदे नमः नमो भस्वाय अश्वाय च वामनाय वामनाय च नमः नमो बृहदे बृहदे च वर्षीयसे वर्षीयसे च नमो वृद्धाय वृद्धाय च समृद्धने समृद्धने च समृद्धन इति समृद्धने नमः नमो अग्र्याय अग्र्याय च प्रथमाय प्रथमाय च नमः आशवे आशवे च आधिराय अधिराय च नमः शीघ्रियाय शीघ्रियाय च शीघ्राय शीघ्राय च नमः ऊर्म्याय ऊर्म्याय च अवस्मन्याय अवस्वन्याय च अवस्मन्यायेत्यवास्मन्याय चेति च स्रोतस्याय च नमः स्रोतस्याय स्रोतस्याय च षड्वीत्याय दीप्याय च चेति च ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय कनिष्ठाय च नमः पूर्वजाय पूर्वजाय च वामनजाय पूर्वाजाय वामनजाय मनजाय च अपरजायेत्यपराजाय नमः नमो मध्यमाय
शवाय नमः नम आशुषेणाय आशुषेणाय च आशुषेणादेत्याशु शाशुरथाय आशुरथाय च आशुरथायेत्याशुरथाय नमः शूराय शूराय च अवबिन्धते विन्दते च अवबिन्धत इत्यवा बिन्धते नमः नमो वर्मिणे वर्मिणे च शरोधिने वयोधिने च नमः नमो बिल्लिने बिल्लिने च अर्जुने अर्जुने च नमः श्रुताय श्रुताय च श्रुतसेनाय श्रुतसेनाय च श्रुतसेनायेति श्रुता सेनाय चेति च दुर्भ्याय दुर्भ्याय च हन्याय हन्याय च हन्यायेत्याहन्याय च नमः नमो दुष्णवे कृष्णवे च प्रवृषाय वृषाय च प्रवृषायेति प्रवृषाय नमः नमो दूताय रूपाय च प्रहिताय प्रहिताय च शनिपायेति प्रहिताय नमः नमो निषङ्गिने संगिने च निषङ्गिने संगिने शुधिमते शुधिमत इति शुधिमते नमः तीक्ष्णेशवे तीक्ष्णेशवे च तीक्ष्णेशव इति तीक्ष्णेशवे आयुधिने आयुधिने च नमः स्वायुधाय आयुधाय च स्वायुधायेति आयुधाय सुधन्वने सुरन्वने च सुधन्वन इति सुधन्वने नमः श्रुत्याय सत्याय च सत्याय सत्याय च नमः नाट्याय नाट्याय च नेत्याय नेत्याय च नमः सूत्याय सूत्याय च सहस्याय सस्याय च नमः नमो नाट्याय नाट्याय च वैशन्ताय वैशन्ताय च नमः गोप्याय गोप्याय च आवट्याय अवत्याय च नमः नववर्ष्याय वर्ष्याय च सावर्ष्याय अमर्ष्याय च नमः नमो मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च विद्युत्यायेति विद्युत्याय नमः नम ईन्द्रियाय इंद्रियाय च चातप्याय आतप्याय च आतप्यायेत्यातप्याय नमः नमो वात्याय वात्याय च रेष्म्याय रेष्म्याय च नमः नमो वास्तव्याय वास्तव्याय च वास्तुवाय वास्तुवाय च वास्तुवायेति वास्तुवाय चेति च सोमाय सोमाय च रुद्राय रुद्राय च नमः स्थाप्राय ताम्राय च अरुणाय अरुणाय च नमः शङ्काय शङ्खाय च पशुपतये पशुपतये च पशुपतय इति पशुपतये नमः उग्राय उग्राय च भीमाय भीमाय च नमः अग्रेवधाय देवताय च अग्रेवधायेत्यग्रेवधाय दूरेवताय दूरेवधाय च दूरेवतायेति दूरेवताय नमः हन्त्रे अग्रे च हनीयसे हनीयसे च नमः वृक्षेभ्यः यो नमः विद्यालयेभ्यो नमः नमस्काराय ताराय नमः शम्भवे भवे च शम्भवे शम्भवे भवे भवे च इति मयः भवे नमः शङ्कराय शङ्कराय च शङ्करायेति शङ्कराय मयस्कराय यस्कराय च मयस्करायेति मयः कराय नमः शिवाय शिवाय च शिवतराय शिवतराय च शिवतरायेति शिवातराय च नमः नमस्तीर्थ्याय तीर्थ्याय च मूल्याय मूल्याय च नमः भार्याय आर्याय च भार्याय आर्याय च नमः प्रदरणाय तरणाय च प्रदरणायेति प्रातरणाय उत्तरणाय उत्तरणाय च उत्तरणायेत्युत्तरणाय
यशस्व्याय भेद्याय शिवत्याय शिवत्याय च प्रवाह्याय वाह्यायेति प्रावाह्याय चेति च हिरण्याय च प्रमथ्याय च प्रमथ्यायेति प्रामथ्याय नमः शिराय च क्षयनाय च नमः प्राक्षिलते नमः गिरिकेभ्यो देवानागं हृदयेभ्यो नमः विक्षीणकेभ्यो नमः क्षीणकेभ्यः नमो विचित्पत्तेभ्यो नमः विचित्पत्तेभ्य इति विचित्पत्तेभ्यः निर्हदेभ्यो नमः निर्हदेभ्य इत्यादिः हदेभ्यः नमः आमीभक्तेभ्यः इत्यामीभक्तेभ्यः नामे अन्धसस्मरे नीललोहिता येषां पुरुषाणाम् येषां पशूनां क्षन्तम्
पुरुषाग्ने क्षयद्वीराय सुम्नम् क्षयद्वीरायेति क्षयत वीराय सुम्नमस्मे अस्मे अस्मै यस्मै अस्तो अस्मित्यस्तु चाचा अधि च एव ब्रूहि योग्यदा अधा च शर्मा यच्छद्दिवरः श्रुतं युवानं भीममुपहत्वमुग्रं रुद्रे रुद्रस्तवानः अन्यन्ते अस्मद्नीवन्तो रुद्रस्य वेषस्य दुर्मतिः सुमना इति सुमना परमे वृक्षे वृक्षायुधं आयुधं निधाय कृत्तिं वसानः आचल विनागं बिभ्रद प्रदागहे कलिगिरिजविलोहिता नमस्ते नमस्ते अस्तु सहस्रगुण्भेदयः अस्मन्नेवन्तु सहस्रशः सहस्रशः सहस्राक्षः रुद्राधिभूम्यामिति भूम्या सहस्रयोजने वा सहस्रयोजन इति सहस्रयोजने तन्वानि तन्मसीति तन्मसि अस्मिन्महते अस्मिन्महत्यर्णवे अन्तरिक्षे श्रीकण्ठा ग्रीवागिति नीलाग्रीवाः श्रीकण्ठा शर्वा श्रीकण्ठागिति श्रीकण्ठाः शर्वा अतः क्षमाचरा समाचरा इति क्षमाचरा नीलग्रीवा श्रीकण्ठाः नीलग्रीवा इति नीलग्रीवाः श्रीकण्ठादिनौ श्रीकण्ठा इति श्रीकण्ठाः रुद्रा उपश्रिता वृक्षेषु सस्मिच्छरा नीलग्रीवा विलोहिता नीलग्रीवा इति नीलग्रीवाः कपर्दिनः अन्येषु विविध्यन्ते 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 आत्मेषु विपदाः जनानि परिरक्षय ऐलमृदा परिरक्षय इति पति रक्षय ऐलमृदा यव्युधः इति यव्युधः ये तीर्थानि प्रचलन्ति श्रुतावन्तः चरन्ति श्रुतावन्तानि संज्ञिनः इति श्रुतावन्तः संज्ञिनः इति संज्ञिनः एतावन्तश्च भूयातुं सः दिशो रुद्राः
सहस्रयोजने सहस्रयोजने वा सहस्रयोजन इति सहस्रयोजने अवतन्नानि जन्मानि तन्मसि तन्मसेति तन्मसे नमो रुद्रेभ्यः रुद्रेभ्यो ये दिव्यान् दिव्यान्ये अन्तरिक्षे ये अन्नं वातः वर्षमिषवः तेभ्यो दशाश प्राचीर्दशाश दक्षिणा दशाश प्रतीचीर्दशाशोरीची दशाशोर्ध्वास्तेभ्यः भ्यो नमः नमस्ते नः पुष्टिवर्धनमिति पुष्टिवर्धनं दिवबन्धनात् मृत्योर्मुक्षेयादित्यमृदात् रुद्रः रुद्रो अग्नौ रुद्रो अप्सुरः यवोषधेषु ईश्वरः रुद्रः रुद्रो तस्मै रुद्राय नमः नमो अस्तु अस्तित्यस्तु तमो एकाच च मे तिस्रः च मे पंच च मे सप्त च मे नव च एकादश च मे त्रयोदश च पंचदश पंचदशेति पंचदश सप्तदश सप्तदशेति सप्तदश नवदश नवदशेति नवदश एकविंशतिः एकविंशतिश्च एकविंशतिरित्येकविंशतिः त्रयोविंशतिः त्रयोविंशतिश्च पंचविंशतिश्च पंचविंशतिरिति पंचविंशतिः सप्तविंशतिः सप्तविंशतिश्च सप्तविंशतिरिति सप्तविंशतिः नवविंशतिः नवविंशतिश्च नवविंशतिरिति नवविंशतिः एकत्रिंशत् भुवनश्च
దేవోమతిథేతి చ దేవోర్మనః బృహస్పతిరుక్తామదాని శతం శత ఉత్థామదాని